श्रीपुरुषोत्तमस्तोत्र नमस्ते भगवानदेव लोकनाथ जगत्पते क्षिरोदवासिनं देवं शेषभोगानुशायिनं वरं वरेण्यं वरदं कर्तारम् अकृतं प्रभुं विश्वेश्वरम् आजं विष्णुं सर्वज्ञम् अपराजितं नीलोत्पलदलश्यामं पुण्डरीकनिवेक्षणम् सर्वज्ञं निर्गुणं शान्तं जगद्दातारव्ययम् सर्वलोकविदातारं सर्वलोकसुखावहं पुराणं पुरुषं वेद्यं व्यक्ताव्यक्तं सनातनं परवराणां सृष्टारां लोकनाथं जगद्गुरुं श्रीवत्सोरस्कसंयुक्तं वनमालाविभूषितं पीतवस्त्रं चतुर्बाहुं शङ्खचक्रगदाधरम् हारक्रीयूरसंयुक्तं मुक्तां गन्धधारिणम् सर्वलक्षणसम्पूर्णं सर्वेन्द्रियविवर्जितं कुटस्थम् अचलं सूक्ष्मं ज्योतिरूपं सनातनं भावाभावं विनिर्मुक्तं व्यापिनं प्रकृते परं नमस्यामि जगन्नाथम् ईश्वरं सुखदं प्रभुम् इत्येवं धर्मराजस्तु पुरन्याक्रोधसन्निधौ स्तुत्वा नानाविधे स्तोत्रे प्रणामम् अकरोद तदा